నా పేరు వి సాహిత్య నేను భారతీయ భవన్స్ పాలకొల్లులో చదువుతున్నాను ఫిఫ్త్ క్లాస్ ఆనంద గీతా యజ్ఞంలో పదకొండవ శ్లోకం నుండి ఇరవై శ్లోకం వరకు చెప్పబోతున్నాను यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर अन्नाद्भवन्ति भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञः कर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितं यद्यदाचरति श्रेष्ठः तत्तदेवेतरोचनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः यदा यदा हि धर्मस्य ग्लानिर्भवति भारता अभ्युत्थानमधर्मस्य तदात्मानां सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां सम्भवामि युगे युगे बीतराग वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो तपसा पूता मद्भावमागताः ये यदा मां प्रपद्यन्ते तांस्तथैव वचाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पाद्यसर्वसहा न कर्माणि लिम्पन्ति न कर्मफले स्पृहा इति मां కర్మభిన సై శ్రీకృష్ణ పరమాత్మ పాదాభివందనమస్ ఓ శ్రీకృష్ణ పరబ్రహ్మణే నమ శ్రీభద్భగద్గీత యారాద్కర్మోయత్రమబందనత్ కర్మ తదత్తం కర్మ కౌంతేరా కౌన్తేరా ముసంగ సమాచార అన్నా න පජ්ජන් නාදන්න සම්බවහා එ්‍යයාබවති පජ්ජන්යෝ ඒයා කල්මසමුබවහ එක්්‍ය දරති ශ್්‍රේෂ්ඨහා වක්ක දේවේතරෝජනහා සයපපරානම්පරතේ සයප්‍රානම්පරුතේ සයප්‍රාණමපෘදේ ලෝකස්ස දනුවද්ධදේ. श्रेयांस्वर मो विगुन पर धर्म स्वरुष्ठिता स्वधर्मे नेदयम से परधर्म भयावह यदा यदा ही धर्म से ग्लानी भवती भारत अभ्युत्थान धर्म से तरात्मन सुजमान्य हम පරිත්‍රාණාය සාධුණ විනාසායතර්ජුෂ්ටුතාම් ධර්ම සම්සාප්ත නාදාය සම්බවානී යුගයුගේ වීතරාය බයක්‍රෝධහ මන්මයාමූ පාශලිතාහ බහෝග්‍යානතපසා පූතාබැටම ගමාතාහ ශ්‍රීගුරු්‍යෝනමහා. నా పేరు కే నిర్వాణి నేను రెండవ తరగతి చదువుతున్నాను నేను భారతీయ విద్యా భవన్స్ గ్రీన్ఫీల్డ్ స్కూల్ నుండి వచ్చాను ओम श्री कृष्ण परब्रह्मणे नमः श्रीमद् भगवद् गीता एज्ञादात् कर्मनोन्यक्त्रा लोको यम कर्म बंधनः तदद्धम कर्म कौन्तेया मुक्त संगह समाचरा अन्नाद भवंति भूतानी पज्यन्यादन संभवः

कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितं यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः सय शयत्प्रमाणं कुरुते लोकस्तदनुवर्तते श्रेयान् स्वधर्मो विगुणः धर्मार्थ स्वनुष्ठिता स्वधर्म निधन श्रेय परधर्मो भयावह यदा यदा धर्म से ग्लार्भवती भारत अभ्युता धर्म से तदात्म ಹರಿಯ ಸಾಧೂ ವಿಶಾಚ ಯುಗೆ ಸಂಭವಾ ಯುಗೇ ವೀತರಗಯಕ್ರೋಧ ಮನ್ಮಯ ಮಾಶ್ರಿಂತ ಬಹವೋ ಜ್ಞಾನತಪಸೂತ ಮದ್ಭಾವಗತಿಯೇ ಯಾಂ ಪ್ರಪದ್ಯತೆ దైవ భజామ్యహం మమ వత్మాను వర్తన్ మనుష్యా పాత్రసర్వ నం కర్మా నిలిపతి నే కర్మఫలే స్పృహ ఇమామ్యోబిజానా జానాతి కర్మవిహీన సే శ్రీకృష్ణ పరమాత్మ మీ పాదాని వన్నమస్తు నేను రెండవ తరగతి చదువుచున్నాను ಪೇರು ಕಡಲಿಗಗನಾ ಓಂ ಶ್ರೀಕೃಷ್ಣ ಪರ ಪರಬ್ರಹ್ಮಣೇ ನಮಃ ಶ್ರೀಮದ್ಭಗವದ್ಗೀತ ಯಜ್ಞರತ್ಕರ್ಮನೇತ್ರ ಲೋಕೋಯಂ ಕರ್ಮ ಬಂದ್ಮಕಾ ಮುಕ್ತಸಂಗಸ ಅನ್ನಿ ಭೂತಿಯದನ್ನ ಸಂಭವ यज्ञार्थ भवति पद्यन्यो यज्ञ कर्म समुद्भवः कर्म ब्रह्म उद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितं यद्यदाचतदृष्टः तत देवेतरोजनः सयत् प्रमाणं कुृते लोकस्त दनवर्तते श्रेयां स्वधर्मो विगुणः परधर्मात् स्वनिष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः यदा यदा हि धर्मस्य ग्लानिद्भवति भारत अभ्युदानमधर्मस्य तदात्मानं मानं सृजमाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनादाय सम्भवामि युगे युगे वीतरागभयक्रोधः मन्मया मामुपासृतः बहवो ज्ञानतपसाः पूतामद्भावमागताः ये यदा मां प्रपद्यन्ते तांस्तैन्दव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्यः पार्थसर्वस्सहा न मां कर्माणि लिपन्ति न मे कर्मफले स्पृहा इति मान्योऽपि जानाति कर्म जय श्रीकृष्ण ले నేను భారతీయ భవన్స్ గ్రీన్ఫీల్డ్ స్కూల్ నుండి వచ్చాను ఇప్పుడు నేను మీ ముందుకు భగవద్గీత శ్లోక చెప్పడానికి వచ్చాను ఓ శ్రీకృష్ణ పరబ్రహ్మనే నమ శ్రీమద్భగవద్గీత యజ్ఞాద कर्मणो नयत्रा लोको यम कर्म बन्धनः तदद्दं कर्म कौन्तेया मुत्त संगह समाचरा अन्न भवन्ति भूतानि पद्यज्ञादन्न संभवः इज्ञाद् भवति पद्यन्यो एक यह कर्म समुद्भवा हा कर्म ब्रह्म हुत ब्रह्माक्षर समुद्भवं तस्माक्षर्व गतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितं यद्यदाचरति श्रेष्ठः सेष्टा हा तत्तदेवेतरो जना हा सा एप्रमानं कुरुते लोकस्ततनुवद्दे श्रेयां स्वदर्मो परधर्मात्विता स्वधर्मेंधन शेयर परधर्मो भयव यदा यदा धर्म से ग्लार्भवती भारत अभ्युदान धर्म से तदा सृजमाम्य हम परीय च दुष्कृताम् धर्मसंस्थापनादाय संभवामि युगे युगे वीतरागभयक्रोधः मन्मया मामुपाश्रितः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यदा मां प्रपद्यन्ते ते तांस्तैन्द भजाम्यहं मम ते मनुष्यः पादसर्वस्य నమాం కర్మా నిలింపతి నే కర్మఫలే స్పృహ ఇది మాంబి జై శ్రీకృష్ణ జై శ్రీకృష్ణ శ్రీ గుర్భ్యో నమ నా పేరు బాలానన్య నేను భారతీయ విద్యాభవన్ గ్రీన్ఫీల్డ్ స్కూల్ నుండి వచ్చాను ఓ श्री कृष्ण कृष्णपरब्रह्मणे नम श्रीमद्भगवदीता यदाकर्मण नेत्रा लोको कर्म बंदन लो कर्म कर्मकते मुक्त समाचरा अन्नाद्भवन्ति भूतानि प्रज्ञन्यादन्न संभवः यज्ञाद्भवति प्रज्ञन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मं भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मा स्वर्गदं ब्रह्मा नित्यं यज्ञ प्रतिष्ठितं यज्ञदाचरिश्रेष्ठः तदरेवेतरोजना सायप्रमाणं कुरुते लोकस्तु धनुमते श्रेयं पदर्मो विगुना हा पदर्मर्ष्वनुष्टिता पदर्मेन दरम्मश्रेय हा पदर्मो भयवा यदा यदा ही दरमस्या कला निर्भवति भारता अभ्युदान्नमधर्मस्य तदात्मानं तु जमाम्यहं परित्राणाय साधूनां विनाशाय च तिष्ठुतां धर्मसंस्थापनादाय सम्भवामि युगे युगे वीतरादयक्रोधा मन्मया मंपाश्रिता बहवो ज्ञान तपसा भूता मद्देदा प्रपद्यं तेन्दे भजाम्य हम मम मा वत्म व्यम ते मनुष्य पादसर्व न मं कर्म लिंपति न मे कर्मफलगृहति मान्यो बीजाती कर्म भी सभ्यते जय कृष्ण. నమస్తే నా పేరు మోక్ష నేను విద్యా భవన్స్ పబ్లిక్ స్కూల్ పాల్కొల్లో చదువుతున్నాను ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమహా శ్రీమద్భగవద్గీత గీత యజ్ఞంలో పదకొండవ శ్లోకం నుండి ఇరవై ఒక శ్లోకం వరకు చెప్పబోతున్నాను యజ్ఞార్థాత్ కర్మణోన్యత్రా లోయం కర్మ तदर्द कर्म कौंते मुक्तसंग सचरा अन्ना भूता पर्जनयाधसम यज्ञा भवती पजन्यो कर्म सभव कर्म ब्रह्मोद्भव ब्रह्माक्षर ब्रह्माक्षरसमुद तस्मा सर्वगत ब्रह्म निज्ञे प्रतिष्ठित यदाचरी श्रेष्ठ तेतरो जन सण कुरुते लोकस्थदुवर्तते श्रेयान्स्वर्मोण परधर्मात्विता स्वधर्मेंदन श्रेय परधर्मो भयावह यदा यदा हि धर्मस्य ज्ञानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानां सृजाम्यहं परित्राणाय साधूनां विनाशाय सदुश्रुतां धर्मसंस्थापनार्ढाय सम्भवामि युगे युगे वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूता मद्भावमागताः ये यधा मां प्रपद्यन्ते తాం సతై భజామ్యహం మమ వట్మాను వర్తన్ మనుష్యా పాఠశర్వసా నం కర్మాణి నమే నే కర్మఫల స్పృహ ఇది మాం యోగి కర్మబీణ సభ్యతే అందరికీ నమస్కారం నా పేరు నిశికా నేను రెండో చదరగతి చదువుతున్నాను మా ఊరు పేరు భీమవరం ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता यज्ञाताकर्मणोन्यत्रा लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेया समाचरा अन्नाद् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञकर्मसमुद्भवः अन्मब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितं यद्यदाचरति श्रेष्ठः तथे वितरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते श्रेयान् स्वधर्मो विगुणः परधर्मा स्वनुस्थितात् परधर्मे स्वधर्मे निधनं श्रेयः परधर्मो भयावहा ി ധന്മസർഭവത്തിഭ്യുത്ഥാനമധന്മസ തന്നുജാമ്യഹം പരിത്രണയധൂ വിനാ ചുശ്യുത സംസ്ഥാനത്തെയഭവാമി യുഗേ യുഗേ വീതരാഗയോധാ മന്മയാശിത ബഹോന तपसा पूता पूतामद्भावमागता ये यदा मां प्रपद्यन्ते तां भजाम्यहं मम वर्त्मानुवर्तन्ते मनुरिक्षात् कविब्रवीत् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योभिजानाति कर्म भिन्न सबध्यते जै श्रीकृष्ण धन्यवादम्